सिनेप्टिक् पैकेज मैनेजर इत्यस्य उपयोगमधिकृत्य सञ्चालिते स्पोकन ट्यूटोरियल मध्ये भवतां स्वागतम्। अस्मिन् ट्यूटोरियल मध्ये वयं सिनेप्टिक् पैकेज मैनेजर इत्यस्य उपयोगद्वारा उबुन्तु मध्ये एप्लिकेशन इत्यस्य संस्थापनं कथं करणीयमिति जानीमः। अस्य कृते अहं ग्नोम एन्वायरन्मेन्ट् डेस्कटॉप इत्यस्मिन् उबुन्तु 10.04 इत्यस्य उपयोगं करोमि। सिनेप्टिक् पैकेज मैनेजर इत्यस्य उपयोगार्थं एडमिनिस्ट्रेटिव राइट्स् भवेत्। इंटरनेट संपर्कः समीचीनः भवेत्। तर्हि प्रथमं सिनेप्टिक् पैकेज मैनेजर उद्घाटयामः। उद्घाटनार्थं कृपया गच्छन्तु सिस्टम् एडमिनिस्ट्रेशन। तत्र सिनेप्टिक् पैकेज मैनेजर इत्यस्य उपरि नुदन्तु। इदानीं किञ्चन अथेन्टिकेशन् डायलॉग बॉक्स दृश्यते यच्च पासवर्ड पृच्छति। अधुना पासवर्ड टङ्कयामः, एंटर नुदामः च। वयं यदा सिनेप्टिक् पैकेज मैनेजर इत्यस्य उपयोगं प्रथमवारं कुर्मः तदा किञ्चन इंट्रोडक्शन डायलॉग बॉक्स दृश्यते। अस्मिन् सिनेप्टिक् पैकेज मैनेजर इत्यस्य उपयोगस्य विषये विवरणं भवति। अधुना अस्मिन् सिनेप्टिक् पैकेज मैनेजर मध्ये किञ्चन एप्लिकेशन अथवा पैकेज इत्येतत् संस्थापयितुं प्रॉक्सी अपि च रिपोजिटरी इत्यनयोः व्यवस्थापनं कुर्मः। एतन्निमित्तं सिनेप्टिक् पैकेज मैनेजर इत्यस्य विंडोज इत्यत्र गच्छामः। कृपया सेटिंग इति गत्वा प्रेफरेन्सेस् उपरि नुदन्तु। प्रेफरेन्स विंडो इत्यत्र बहूनि टैब्स् दृश्यन्ते। नेटवर्क इत्यस्य व्यवस्थापनार्थं प्रॉक्सी सेटिंग उपरि नुदन्तु। प्रॉक्सी सर्वर इत्यस्मिन् डायरेक्ट कनेक्शन अपि च मैन्युअल कनेक्शन इति द्वौ विकल्पौ स्तः। अहं मैन्युअल कनेक्शन इत्यस्य उपयोगं करोमि यच्च अत्र दृश्यते। भवन्तः स्वोचितं विकल्पं चित्वा ऑथेन्टिकेशन इत्यस्य उपरि नुदन्तु। अधुना स्क्रीन उपरि एचटीटीपी ऑथेन्टिकेशन विंडो दृश्यते। अत्र यदि अपेक्षितं तर्हि यूजरनेम अपि च पासवर्ड टङ्कयित्वा ओके इति नुदन्तु। अधुना परिवर्तनं कर्तुं अप्लाई इत्यस्य उपरि नुदन्तु। विंडो इत्यस्य पिधानार्थं ओके इति नुदन्तु। अधुना पुनः प्रतिगच्छन्तु सेटिंग अपि च रिपोजिटरीज़ इति नुदन्तु। स्क्रीन उपरि सॉफ्टवेयर सोर्सेस् इति विंडो दृश्यते। उबुन्तु सॉफ्टवेयर इत्यस्य डाउनलोड कर्तुं बहूनि मूलानि सन्ति। अधुना डाउनलोड फ्रॉम इत्यस्य ड्रॉप डाउन मेन्यू इत्यस्य उपरि नुदन्तु। अपि च रिपोजिटरीज़ इत्यस्य सूचीं द्रष्टुं माउस इत्यस्य सूचिकां तत्रैव स्थापयन्तु। तत्र अदर्स इति विकल्पः सर्वर इत्यस्य सूचीं दर्शयति। एतद् विंडो पिधानं कर्तुं कैन्सल इति नुदन्तु। अहं सर्वर फॉर इंडिया इत्यस्य उपयोगं कुर्वन् अस्मि। सॉफ्टवेयर सोर्सेस् इत्यस्य पिधानार्थं क्लोज़ इति नुदन्तु। अस्य उपकरणस्य उपयोगस्य विषये ज्ञातुम् अहम् उदाहरणार्थं वीएलसी प्लेयर संस्थापयामि। यदि सिनेप्टिक् पैकेज मैनेजर इत्यस्य उपयोगं प्रथमवारं कुर्वन्तः सन्ति तर्हि भवद्भिः पैकेज इत्यस्य रीलोड करणीयं भविष्यति। अतः टूल बार मध्ये रीलोड इत्यस्य उपरि नुदन्तु। अत्र किञ्चित् प्रतीक्षणीयं भवेत्। अत्र वयं इंटरनेट द्वारा पैकेजेस् स्थानान्तरितं भवति अपि च अपडेटेड भवति इति द्रष्टुं शक्नुमः। यदा रीलोडिंग इत्यस्य प्रक्रिया समाप्यते तदा क्विक सर्च बॉक्स इत्यस्य उपरि गच्छन्तु यच्च टूल बार मध्ये अस्ति। अपि च VLC इति टङ्कयन्तु। अत्र वयं सर्वविधानि VLC पैकेजेस् सूचिबद्धानि द्रष्टुं शक्नुमः। VLC पैकेज इति चेतुं कृपया चेक बॉक्स उपरि नुत्वा मेन्यू बार उपरि प्रदर्शितं मार्क फॉर इंस्टॉलेशन इति विकल्पं चिन्वन्तु। अत्र किञ्चन डायलॉग बॉक्स दृश्यते यस्मिन् रिपोजिटरी पैकेजेस् इत्यस्य सम्पूर्णसूची अस्ति। सर्वं डिपेंडेन्सीज पैकेजेस् स्वतः मार्क भवेत् इत्येतदर्थं मार्क इत्यस्य उपरि नुदन्तु। टूल बार प्रति गच्छन्तु अपि च अप्लाई इति नुदन्तु। अधुना किञ्चन सम्मरी विंडो दृश्यते यस्मिन् च संस्थापनस्य विवरणं भवति।
संस्थापयितुम् Apply इति नुदन्तु। संस्थापनप्रक्रिया पैकेज इत्यस्य संख्यां परिमाणं च आधारीकृत्य किञ्चित् समयं स्वीकरोति। यदा संस्थापनप्रक्रिया समाप्ता भवति तदा डाउनलोडिंग पैकेजेस् फाइल इति विंडो पिहितं भवति। अधुना वयं परिवर्तनं जायमानमस्ति इति द्रष्टुं शक्नुमः। वयम् अधुना VLC इति प्रयोगः संस्थापितः इति द्रष्टुं शक्नुमः। सिनेप्टिक् पैकेज मैनेजर विंडो इत्येतस्य पिधानं कुर्मः। अधुना VLC प्लेयर इति प्रयोगः सफलतापूर्वकं संस्थापितः वा न वा इति सत्यापितं कुर्मः। एतत् कर्तुं गच्छामः एप्लिकेशन्स् साउण्ड एण्ड वीडियो। अत्र वयं VLC मीडिया प्लेयर सूचिबद्धं द्रष्टुं शक्नुमः। अर्थात् VLC सफलतापूर्वकं संस्थापितम् अस्ति। एवमेव वयं सिनेप्टिक् पैकेज मैनेजर इत्यस्य उपयोगद्वारा अन्यप्रयोगान् अपि संस्थापयितुं शक्नुमः। अधुना सारांशं वदामि। अस्मिन् ट्यूटोरियल मध्ये वयं सिनेप्टिक् पैकेज मैनेजर इत्यस्मिन् प्रॉक्सी अपि च रिपोजिटरी इत्यस्य व्यवस्थापनं कर्तुं ज्ञातवन्तः। अपि च कथं सिनेप्टिक् पैकेज मैनेजर इत्यस्य उपयोगेन एप्लिकेशन् अथवा पैकेजेस् इत्यस्य संस्थापनं करणीयमिति ज्ञातवन्तः। स्पोकन ट्यूटोरियल इत्ययं प्रकल्पः टाक् टु ए टीचर इत्यस्य प्रकल्पस्य भागः अस्ति, यस्य विषये राष्ट्रिय साक्षरता मिशन इति संस्था ICT इत्यस्य माध्यमेन कर्तुं समर्थितवती अस्ति। अधिकविवरणम् अधोनिर्दिष्टे जालपुटे उपलभ्यमस्ति। अस्य प्रतेः अनुवादकर्त्री संस्कृतभारती अस्ति। अस्य प्रवाचकः देहलीतः वासुदेवः अस्ति। ट्यूटोरियल इत्यस्मिन् भागं गृहीतवद्भ्यः सर्वेभ्यः धन्यवादाः।